वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। शङ्करं शङ्कराचार्यं केशवं बादरायणम् सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नत्वा श्रीभारतीतीर्थविद्यारण्यमुनीश्वरौ नत्वा श्रीभारतीतीर्थविद्यारण्यमुनीश्वरौ श्रीभारतीतीर्थविद्यारण्यमुनीश्वरौ अधीमहे पञ्चदशीं कैवल्यपदसिद्धये अधीमहे पञ्चदशीं पञ्चदशीं कैवल्यपदसिद्धये कैवल्यपदसिद्धये अधिष्ठानतया देगद्वयावच्छिन्नचेतनः अधिष्ठानतया अधिष्ठानतया देहद्वयावच्छिन्नचेतनः देहद्वयावच्छिन्नचेतनः कूटवन्निर्विकारेण स्थितः कूटस्थ उच्यते कूटस्थनिर्विकारेण कूटस्थनिर्विकारेण स्थितः स्थितः कूटस्थ कूटस्थ उच्यते। उच्यते कूटस्थे कल्पिता बुद्धिस्तत्र चित्प्रतिबिम्बकः कूटस्थे कूटस्थे कल्पिता कल्पिता बुद्धिस्तत्र बुद्धिस्तत्प्रतिबिम्बकः चित्प्रतिबिम्बकः प्राणानां धारणाजीवः संसारेण स युज्यते प्राणानां प्राणानां धारणा जीवः धारणाजीवः संसारेण स संसारेण स युज्यते। युज्यते जलव्योम्ना घटाकाशो यथा सर्वस्तिरोहितः जलव्योम्ना जलव्योम्नाघटाकाशो घटाकाशो यथा यथा सर्वस्तिरोहितः सर्वस्तिरोहितः तथा जीवेन कूटस्थः सोऽन्योन्याध्यास उच्यते तथा तथा जीवेन जीवेन कूटस्थः कूटस्थः शून्योऽन्याध्यास सोऽन्योन्याध्यास उच्यते। उच्यते
अयं जीवो न कूटस्थं विविनक्ति कदाचन। अयं अयं जीवो न जीवो न कूटस्थं कूटस्थं विविनक्ति विनक्ति कदाचन। कदाचन। अनादिरविवेकोऽयं मूला विद्येति गम्यताम्। अनादिरविवेकोऽयं अनादिरविवेकोऽयं मूला मूला विद्येति विद्येति गम्यताम्। गम्यताम्। अधिष्ठानतया यः कूटवत् निर्विकारेण स्थितः भवति सः कूटस्थः इति उच्यते। अस्मिन् कूटस्थे इत्युक्ते निर्विकारे चैतन्ये बुद्धिः कल्पिता अस्ति। तस्यां बुद्धौ एव चित् इत्युक्ते चैतन्यस्य आभासः भवति। बुद्धौ चित् प्रतिबिम्बकः, सः एव चित् प्रतिबिम्बकः। प्राणानां धारणात् जीवः इति कथ्यते। सः जीवः संसारेण युज्यते, बध्यते। यथा घटे स्थित जलेन घटाकाशः आच्छादितः भवति, तिरोहितः भवति, तथा एव जीवेन, जीवेन इत्युक्ते बुद्धि प्रतिबिम्बितेन चिदाभासेन कूटस्थः आच्छादितः भवति। यद्यपि कूटस्थः निर्विकारः अधिष्ठानः कूटस्थः, सः कूटस्थः चिदाभासेन आच्छादितः भवति, आच्छादितः इव। अतः एषः एव कूटस्थ जीवयोः अन्योन्य अध्यासः, अन्योन्य अध्यासः भवति। जला घटाकाशः जलाकाशेन आच्छादितः, कूटस्थः तद्वत् चिदाभासेन आच्छादितः। तेन परस्परम् अध्यासः भवति। अयं जीवः अज्ञानिजीवः, अतः कूटस्थं कदाचन कदापि विविच्य न जानाति, पृथक्कृत्य न जानाति। न जानाति इत्युक्ते अज्ञानम्। अतः अयम् अविवेकः अनादिः भवति। तस्य एव मूला विद्या इति गम्यताम्, मूला विद्या इति बोद्धव्या। मूला विद्या इत्युक्ते या यत् अज्ञानम् अविवेकः अनादिः भवति, सा अविद्या, या अविद्या तेन कूटस्थः आच्छादितः भवति। तेन परस्परं भ्रमः अध्यासः भवति। सा अविद्या मूला विद्या इति गम्यताम्, अवगम्यताम्। अनन्तरं 26तमः श्लोकः अपि दृष्टः एव, तथापि पुनः एकवारं दृष्ट्वा 27 श्लोकं पठामः।
विक्षेपवृत्तिरूपाभ्यां त्रिधा विद्या व्यवस्थिता विक्षेपावृत्तिरूपाभ्यां द्विधा विद्या व्यवस्थिता व्यवस्थिता न भाति नास्ति कूटस्थ इत्यापादनमावृत्तिः. Yeah, 1 minute. इति आपादानमावृत्तिः इति. What is written here? This is not proper. अत्र दोषः अस्ति. आपादन आपादनम न तो आपादानम. I checked the other टीका. This is another. अच्युतराय मोदक टीका, रामकृष्ण तत्वदीपिका स्थगितम्. अत्रापि इत्यापादानम् आपादनम् एव अत्रापि आपादनम् इत्युक्ते व्यवहारहेतुः. लिंगन सोमयाजी लिखिता व्याख्या टीका अत्रापि इति आपादनम् आवृत्तिः इति अन्यासु टीकासु एव तावदेव उक्तः. अतः आपादनं न तु आपादानं. Like what Sumati said in the last class, it is correct. It is apad nich nichantarupam. I said in the last class, I would clarify. आपादनम् आपादनम् इत्युक्ते अत्र टीकाकारेण एव उक्तः व्यवहार हेतुः आरोपणम् इत्यर्थः. ओके. न भाति नास्ति कूटस्थ इत्यापादनमावृत्तिः. न भाति नास्ति कूटस्थ इत्यापादनमावृत्तिः. आपूर्वक पदातोः निजन्त रूपम निच प्लस ल्युट्. अविद्यायाः द्वे शक्ति भवतः आवरणशक्तिः इत्युक्ते आवृत्तिः, विक्षेपशक्तिः इत्युक्ते विक्षेपः. या शक्तिः सत्यं वस्तु आच्छादयति सा शक्तिः आवरणशक्तिः आवृत्तिः. या शक्तिः असत्यं जगत् जनयति सा विक्षेपशक्तिः. आवरणशक्त्या सत्यवस्तु आच्छादनं, विक्षेपशक्त्या असत्य जगत् प्रतिपादनम्. सूर्यस्य प्रकाशः यथा मेघैः आच्छादितः भवति तद्वत् अविद्यायाः आवरणशक्तिः आवृत्तिः. यद्यपि कूटस्थ चैतन्यं स्वप्रकाशं भवति तथापि आच्छादयति इव. कथं मेघैः सूर्यस्य आच्छादनं सम्भवति? अस्माकं कृते एव आच्छादितः इव दृश्यते, अतः एव इव. अतः वास्तविकतया अस्याः आवरणशक्तेः कार्यद्वयं भवति. प्रथमः असत्व आपादकम् इत्युक्ते आत्मा ब्रह्म नास्ति. असत्व आपादकं प्रथमकार्यं नास्ति, कूटस्थः नास्ति. अभार आपादकं द्वितीयकार्यम् आत्मा न भाति न प्रकाशते. अज्ञानेन प्रकाश अभावः. एवं कूटस्थः नास्ति. कूटस्थः इत्युक्ते आत्मा
कुटस्थः आत्मा नास्ति न च भाति न प्रकाशते इति यत् अज्ञानपूर्वं ज्ञानं तदेव आपादनम् इति कथ्यते। आपादनं सा एव आवृत्तिः इति उच्यते। अज्ञानपूर्णम् अज्ञानं ज्ञानपूर्णं ज्ञानं तदेव आपादनम्। आपादनम् आवृत्तिः। असत्व आपादकम् अभान आपादकम् इति अज्ञान आवरणशक्तेः कार्यद्वयम् अस्ति। असत्व आपादकेन आत्मा नास्ति इति बुद्धिः भवति। अभान आपादक आपादकेन आत्मा न प्रकाशते इति अनुभवः नित्यानुभवः। विक्षेपशक्तिः आवृत्तिशक्त्या आत्मा आच्छादितः भवति। विक्षेपशक्तिः किं करोति? आत्मा अतिरिक्तं देह मन संसारादिकम् असत्यं जगत् सत्यवत् दर्शयति। तदेव विक्षेपशक्तेः कार्यम्। यद्यपि जगत् मिथ्या भवति तथापि सत्यवत् दर्शयति। सा एव तदेव विक्षेपशक्तेः कार्यम्। यथा रज्जोः आवरणशक्त्या अनन्तरं सर्पस्य विक्षेपः। अतः न भाति नास्ति इति आपादनम् आवृत्तिः आवरणशक्तिः। उक्त्वा अग्रिमश्लोके अज्ञानी कथम् अस्याः आवरणशक्तेः प्रभावं स्वस्मिन् व्यवहारे दर्शयति इति आचार्यः अग्रिमश्लोके स्पष्टीकरोति। पश्यामः 27तमः श्लोकः। अज्ञानी विदुषा पृष्ठकूटस्थं न प्रबुध्यते। अज्ञानी विदुषा विदुषा पृष्टः पृष्ठकूटस्थं न कूटस्थं न प्रबुध्यते। प्रबुध्यते। न भाति नास्ति कूटस्थ इति बुद्ध्वा वदत्यपि। न भाति नास्ति नास्ति कूटस्थ कूटस्थ इति इति बुद्ध्वा बुद्ध्वा वदत्यपि। वदत्यपि। अज्ञानी अस्ति। सः अज्ञानी पृष्टः भवति। केन? विदुषा पृष्टः अपि अज्ञानी कूटस्थं न प्रबुध्यते। न भाति न अस्ति इति एव बुद्ध्वा वदति। यदा कश्चित् अज्ञानी पुरुषः विदुषा इत्युक्ते शास्त्रज्ञेन अथवा गुरुणा कूटस्थः आत्मा कः इति पृष्टः भवति। तदा कूटस्थं न प्रपद्यते न प्रबुध्यते। अज्ञानी स्वानुभूत्या कूटस्थः नाति कूटस्थः न भाति इति एव वदति। अज्ञानिनां कृते कूटस्थः नास्ति न भाति। सः अज्ञानी यदा विदुषा पृष्टः भवति कूटस्थः आत्मा कः इति यदा पृष्टः भवति तदा तस्य उत्तरं कथं भवति? आत्मा नास्ति, आत्मा न भाति इत्येव वदति अज्ञानी। अज्ञानी अविवेकी पुरुषः, संसारी पुरुषः, अज्ञानी मूढः अविवेकी। सः अज्ञानी, तस्य ज्ञानं नास्ति, अतः एव अज्ञानी। विदुषा
कः विदुषः? तत्त्वज्ञानी, ज्ञानी अथवा गुरुः, तत्त्वदर्शी। यदा तत्त्वदर्शिना अज्ञानी पृष्टः, कूटस्थ कूटस्थः अस्ति वा, कूटस्थकं जानासि वा इति यदा पृष्टः, तदा अज्ञानी वदति कूटस्थः नास्ति, न भाति, न नास्ति एव इति वदति। कूटस्थं न प्रबुध्यते। अहम् आत्मा निर्विकारः कूटस्थः इति वास्तविकं स्वरूपं न प्रबुध्यते, न प्रतिपद्यते, न स्वीकरोति, न जानाति। अतः एव अज्ञानी, न जानाति। अतः सः उच्यते न भाति, आत्मा न प्रकाशते। न प्रकाशते इत्युक्ते आत्मा प्रकाशते एव, न भाति इत्युक्ते मम अनुभवे न आगच्छति आत्मा। सः वदति अज्ञानी। यदा विदुषा पृष्टः, सः सः अज्ञानी वदति मम अनुभवे न भाति, आत्मा न प्रकाशते, नास्ति अपि, आत्मा न विद्यते। अतः इत्युक्ते आत्मा असत्, आत्मा नास्ति, न भाति, नास्ति इति। एतादृशमेव तस्य प्रकारद्वयम् इति, नास्ति न भाति इति प्रकारद्वयं भवति। बुद्ध्वा इत्युक्ते तस्य इति निश्चित्य गृहीत्वा बुद्ध्वा वदति। यदा आचार्यः अज्ञानिनं पृच्छति, तव शरीरमनोबुद्धीनां पश्चात् प्रकाशमानः निर्विकारकूटस्थः आत्मा कः इति यदा पृच्छति, कः आत्मा कः, किं तत् त्वं जानासि इति, तदा अज्ञानी आवृत्तितत्वात् तस्य आत्मज्ञानं नास्ति, आवृत्तिचित्तत्वात् तस्य चित्तम् आवृत्त्या, आवरणशक्त्या आवृत्तम् आच्छादितं भवति। अतः आवृतचित्तत्वात् सः वदति अज्ञं तु कोऽपि आत्मा न दृश्यते, तस्य सत्ता अपि कुत्रापि न, अहं न जाने, अतः नास्ति न भाति इति वदति। कूटस्थः नास्ति, नास्ति इति वाक्यम् असत्व आपादक आवृत्तिः, एषा एव असत्व आपादक आवृत्तिः। पूर्वं मया उक्तम् आवरणशक्तेः कार्यद्वयम् अस्ति। असत्व आपादक आवृत्तिः प्रथमकार्यम्, आत्मा नास्ति। अज्ञानेन कूटस्थचैतन्यं नास्ति इति मन्यते अज्ञानी। एषा एव असत्व आपादक आवृत्तिः। कूटस्थः न भाति, मम अनुभवे न प्रकाशते आत्मा इति निश्चयेन वदति, बुद्ध्वा वदति इति निश्चयेन वदति। एषा अभान आपादक आवृत्तिः। असत्व आपादक आवृत्तिः अस्ति, तेन कूटस्थः नास्ति। अभान आपादक आवृत्तिः अस्ति, तेन कूटस्थः न भाति, न प्रकाशते इति निश्चित्य वदति। कः? अज्ञानी। एषा एव अविद्यायाः आवृत्ति शक्तिः भवति। आवरणशक्तिः अथवा आवृत्तिः, यद्यपि सत्यं वस्तु विद्यते, आत्मा विद्यते, कूटस्थः विद्यते, तथापि विद्यमानमपि अविद्यमानम् इव भासयति। का आवरणशक्तिः?
विद्यमानं सत्यवस्तु अविद्यमानम् इव भासयति। प्रकाशमानं सत्यवस्तु अप्रकाशमानम् इव करोति आवृत्तिः आवरणशक्तिः। अतः अज्ञानिनः दृढभ्रमः अस्ति, दृढभ्रमः अस्ति। अतः सः वदति आत्मा नास्ति न भाति इति वदति, बुद्ध्वा वदति, निश्चित्य वदति, न भाति न अस्ति इति। स्वयं बुद्ध्वा, बुद्ध्वा इत्युक्ते स्वयं बुद्ध्वा अनुभूय तस्य अज्ञानिनः अनुभूतिः। यद्यपि तस्य एषः एव अनुभवः अज्ञानकृतः भ्रान्तः, तथापि आवरणशक्तिः तस्य बुद्धौ एतावती दृढा भवति। अतः तेन आत्मनः प्रकाशमानत्वम् आत्मनः साक्षात् निरस्यति। अतः तस्य कृते, अज्ञानिनः कृते आत्मा नास्ति न भाति, तदेव आवरणशक्तेः कार्यम्। आत्मा अस्ति इति तेन स्वीकर्तुं न शक्यते। अस्य कारणं बुद्धिगतं मूलकारणम् आवृत्तिः। बुद्ध्वा, अत्र आचार्यः बुद्ध्वा इति उक्तः। बुद्ध्वा इति अज्ञानी स्वस्य अंतःकरणे आत्मनः दर्शनं न प्राप्नोति, न जानाति। अतः वदति अहं तु स्थूलः कृशः, अहं पुरुषः स्त्री इति। कूटस्थः नाम कस्यचित् आत्मा नास्ति इति मम अनुभवः, नास्ति इति अनुभवः इति अनुभूतिरूपेण सः आत्मनः अभावः उपस्थापयति। एषा आवरणशक्तिः। एतावदेव आवरणशक्तेः अभिव्यञ्जनं भवति, नास्ति न भाति इति। एतत्तु उपनिषदि अपि उक्तम्। कुत्र? असुर्यानामते लोकाः अन्धेन तमसावृताः ताकुंसे प्रेत्याभिगच्छन्ति ये केचात्महनो जनाः इति ईशा अस्य उपनिषदि अपि उक्तम्। ये जनाः आत्मानं न जानन्ति ते आत्महनः इति उपनिषत् वदति। ते आत्मनः इति उच्यन्ते। आत्महनः आत्मघातकाः। ते अज्ञानरूपेण अन्धेन तमसा आवृताः सन्तः संसारचक्रे भ्रमन्ति। मुण्डकोपनिषदि अपि अस्माभिः दृष्टम्। अविद्यायामन्तरे वर्तमानाः स्वयं धीराः पण्डितं मन्यमानाः अज्ञानिनः आवरणशक्त्या आवृताः सन्तः स्वयमेव ज्ञाने प्रतिष्ठिताः इति मन्यन्ते, इति मन्यमानाः भ्रमन्ति। कुत्र? संसारे भ्रमन्ति। अविद्यायाः अन्तरे अन्तः स्थिताः मूढाः जनाः स्वयमेव बुद्धिमन्तः इति मन्वानः स्वस्य अज्ञानजनितम् अनुभवं सत्यम् इति मत्वा संसारे भ्रमन्ति। जङ्गन्यमानाः पर्यन्ति मूढाः अन्धेनैव नीयमानाः यथान्धः इति उपनिषदि अपि उक्तम्। गीतायामपि भगवता उक्तम् अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितम्। मूढाः अज्ञानिनः मां न जानन्ति। माम् इत्युक्ते अहं निर्विकारः कूटस्थः न, ते न मां न जानन्ति,
जानन्ति अजानन्तः किं करोति परं भावम् अजानन्तः मम भूतमहेश्वरं मां मानुषीं मां केवलं मनुष्यरूपेण पश्यन्ति वास्तविकरूपं न प्रतिपद्यन्ते इति गीतायामपि भगवता उक्तम् अतः अतः एवं उपनिषदि अपि अज्ञानी जनः कथम् आवरणशक्त्या पीडितः भवति इति बहुषु स्थलेषु इति इति उक्तमस्ति अतः अस्मिन् श्लोके आचार्यः विद्यारण्य मुनयः स्पष्टयन्ति यत् अज्ञानिनः वचने कोऽपि आधारः नास्ति सः तु तस्य कृते स्वस्य अविद्या वशात् ब्रह्मात्मिका एव अनुभूतिः अस्ति नास्ति न भाति इति अतः विवेकजन्य ज्ञानेन एव अस्य ब्रह्मस्य निवृत्तिः भवति यदि विवेकजन्य ज्ञानं यदि ज्ञानं न यदि प्रमाणजन्य ज्ञानं न संभवति इत्युक्ते सः अज्ञानी स्वस्य अज्ञानं स्वीकृत्य कञ्चित् आचार्यं प्रति गत्वा अज्ञान निवृत्तये यदा ज्ञानं याचते तदा एव तस्य अज्ञानस्य निवृत्तिः संभवति नो चेत् न भवति सः संसारे भ्रमति एव सदा भ्रमति एव इति आचार्यस्य कथनम् इदानीं टीका ननु अविद्यायाः तत्कृत आवरणस्य आवरणम् अविद्यायाः कार्यं तत्कृत च सद्भावे किं प्रमाणम् इति आशङ्क्य भवान् वदति आवरणशक्तिः अस्ति अविद्यायाः कृतम् आवरणमस्ति वदतु किं प्रमाणं तस्य सद्भावे तस्य अस्तित्वविषये किं प्रमाणम् इति आशङ्क्य इति यदि प्रश्नः पृच्छेत् यदि तस्य उत्तरम् आचार्यः प्रमाणम् आशङ्क्य लोकानुभवः एव इति आह अज्ञानी इति विदुषा कूटस्थं किं जानासि इति पृष्टः अज्ञानी केनापि विदुषा कूटस्थः किं त्वं जानासि इति अज्ञानी पृष्टः तं किं वदति न जानामि कूटस्थं न जानामि इति अज्ञानम् अनुभूय वदति किं वदति कूटस्थं न जानामि यद्यपि स्वयं एव आत्मा कूटस्थः सः तथापि न जानामि इति वदति अज्ञानम् अतः एव उक्तम् अज्ञानं न जानामि इति अज्ञानम् अनुभूय वदति अयम् अविद्यानुभवः अविद्यायाः अनुभवः अस्ति न केवलम् अज्ञान अनुभवम् एव वक्ति अपि तु नास्ति न भाति कूटस्थः इति कूटस्थ अभाने अभावम् इत्युक्ते कूटस्थस्य अभावः आत्माभावः आत्मनः अभानमपि च अनुभूय वदति आत्मनः अभावः आत्मनः अभानः अभानम् अनुभूयः तदेव तत् अनुभूयः आत्मनः अभावस्य अनुभवः आत्मनः अभानस्य अनुभवः अपि अस्ति
कस्य अज्ञानिनः अनुभूय वदति अयम् अनुभूयः वदति आत्मा नास्ति आत्मा न भाति इति। अयमेव आवरणानुभवः। अतः उभयत्र अनुभवः प्रमाणम् इति भावः। प्रमाणम् अनुभवः प्रमाणम् अस्ति। केषां कृते? अज्ञानिनां कृते अनुभवः एव प्रमाणम्। तेषां कृते अज्ञानिनां कृते अनुभवः अयम् आवरणम् अनुभवः एक्स्पीरियन्स्ड्। अतः उभयत्र उभयत्र इत्युक्ते अभाव आपादकम् उभयत्रापि इत्युक्ते नास्ति न भाति इति उभयत्र अनुभवः प्रमाणम् इति भावः। अज्ञानिनां कृते प्रमाणम्। कथम् अनुभवः प्रमाणं भवति वा? अनुभवं कथं प्रमाणं भवति? यद्यपि आकाशः नीलवर्णवत् दृश्यते तथापि आकाशस्य वर्णः कः? आकाशस्य कोऽपि वर्णः नास्ति। यद्यपि अस्माकं कृते अनुभवः अस्ति, वयं पश्यामः आकाशस्य वर्णः नीलः इति, तथापि आकाशस्य वर्णः नास्ति। अत्र अनुभवः, यद्यपि अनुभवः अस्ति नीलवर्ण अनुभवः, तथापि प्रमाणेन इति वैज्ञानिक प्रमाणेन तथा प्रत्यक्षादि प्रमाणेन ज्ञातुं शक्यते आकाशस्य वर्णः नास्ति। अतः अनुभवः कथं प्रमाणं भवति? भवितुं न अर्हति। तद् आचार्यः अग्रिमे श्लोके वदति। इदानीम् 28तमः श्लोकः। स्वप्रकाशे कुतो विद्यात् तां विना कथमावृतिः। स्वप्रकाशे कुतो विद्यात् तां विना कथमावृतिः। इत्यादि तर्कजालानि स्वानुभूतिर्ग्रसत्यसौ। इत्यादि तर्कजालानि स्वानुभूतिर्ग्रसत्यसौ। स्वप्रकाशे कूटस्थे इति अर्थः। स्वप्रकाशः स्वयं ज्योतिः। स्वप्रकाशः आत्मा स्वयं ज्योतिः। स्वयं ज्योतिः आत्मा। The previous shloka, the view of Ajnani is said. Now in this here, the Purva Pakshi, the Ajnani, raised question. Swaprakashe kutaste स्वयं प्रकाशः स्वप्रकाशः स्वयं ज्योतिः कुतः कथं कस्मादेतोः अविद्या संभवति अज्ञानं संभवति। अविद्या अज्ञानं कथं संभवति? तां विना, तामिति अविद्यां विना अज्ञानं विना कथम् आवृत्तिः केन प्रकारेण आवृत्तिः इत्यादि तर्कजालानि स्वानुभूतिः असौ ग्रसति। स्वस्य अनुभूतिः स्वानुभूतिः। अत्र आचार्यः विद्यारण्य मुनिः वदति यत् वदति पूर्वपक्षिणः मतं वदति, अज्ञानिनः मतं।
अज्ञानी किं वदति? अज्ञानिनां कृते आत्मा नास्ति, कुटस्थः नास्ति। अनुभवः एव तेषाम् अनुभवः अस्ति, आत्मा नास्ति इति ते वदन्ति। आत्मा नास्ति अतः न भाति। अतः वदन्ति ते आत्मा स्वप्रकाशः भवतु अस्ति। यथा सूर्ये सर्वप्रकाशे सूर्ये अंधकारः न संभवति। सूर्य अंधकारस्य श्रुतिः न संभवति वा? न संभवति। तथा एव स्वप्रकाशे आत्मनि अविद्या कथं संभवति? कुतः? कथं भवितुम् अर्हति अविद्या? स्वप्रकाशे आत्मनि कूटस्थे अविद्या। कुतः अविद्या? कुतः अविद्या? कथं? तस्मादेतोः अविद्या संभवति। यथा सूर्ये अंधकारः यथा न संभवति तथा कथं संभवति? अतः अविद्या न अनु न उपपत्तिः, अविद्यायाः अनुपपत्तिः। तदेव तत्र पूर्वपक्षिणा उक्तम्, अविद्यायाः अनुपपत्तिः, नाट् अनटेनेबिलिटी ऑफ अविद्या। आत्मा सेल्फ लुमिनस शाइनिंग, हाउ कैन अविद्या संभवति आत्मनि? कुतः? तां विना यदि अविद्या नास्ति, भवतु यदि अविद्या नास्ति तर्हि अविद्या विना आत्मनः आवृत्तिः कथं संभवति? यदि अविद्या एव नास्ति तां विना, तर्हि अविद्या विना आवृत्तिः कथं संभवति? आत्मा which is self luminous kutastha, how it can have ignorance, and without it how atma could be achaditah bhavati, atma could be obscured iti prashnah iti purvapakshi. Now for that we say इति इत्यादि तर्कजालानि स्वानुभूतिः असौ तर्कजालानि असौ स्वानुभूतिः ग्रसति। स्वानुभूतिः ग्रसति। एतानि सर्वाणि तर्कजालानि, all this तर्कजाला is his arguments. तर्कजेतानि इत्यादि तर्कजालानि, शुष्कतर्कानि, Tarkaja, this network of dry arguments. Ityadi tarkajalani. Iti adihi yesham tani ityadini. Tarkanam jalani tarkajalani. Ityadini cha tani tarkajalani. Ityadi tarkajalani karmadaraya. Bhaguru garbita karmadaraya samasa. This network of dry arguments. असौ ग्रसति, कः ग्रसति? ग्रसति भक्षयति इत्युक्ते बाधते। ग्रसति ग्रसदातु अदने भक्षणे। असौ इति स्वानुभूतिः, स्वस्य अनुभवः, स्वानुभूतिः, प्रत्यक्षानुभवः। अहम् अज्ञः इति ज्ञानं ग्रसति, इट जस्ट डिवोर्स. It just divorce. So, लोके सर्वेषाम् अपि अहम् अज्ञः, अहम् आत्मानं न जानामि इति स्वानुभूतिः अस्ति। यदि कश्चन वदेत् सूर्यस्य प्रकाशः अस्ति अतः अन्धकारः न सम्भवति इति,
रात्रौ दृष्टम् अन्धकारं कोऽपि रात्रौ अन्धकारः अस्ति, सूर्यः नास्ति अतः अन्धकारः। अन्धकारः प्रत्यक्षानुभूतः। यदा सूर्यस्य प्रकाशः अस्ति तदा अन्धकारः न सम्भवति इति तर्केण रात्रौ दृष्टम् अन्धकारं कोऽपि आक्षेप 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 आक्षेपेतु आक्षेप आक्षिप्तं तस्य निरसितुं न शक्नोति, आक्षिप्तुं न शक्नोति। अतः अन्धकारः प्रत्यक्षानुभूतः। अन्धकारः प्रत्यक्षेन अनुभूतः भवति। तथा एव आत्मनः यद्यपि स्वप्रकाशत्वे सत्यपि अहम् अज्ञः इति अनुभवः तु प्रसिद्धः एव। अतः स्वानुभूत्या यः सिद्धः भवति, यः अर्थः, सः तत्र युक्तिभिः एतत् नास्ति इति वक्तुं न शक्यते। अतः एव उक्तम् अनुभूतिः सर्वान् तर्कान् ग्रसति, भक्षयति। अनुभूतिः सा अविद्या एव वेदान्ते अनिर्वचनीया। अविद्या कुतः अविद्या, कथम् अविद्या इति यथा अज्ञानिना पृष्टः कथम् अविद्या, कुतः अविद्या सम्भवति। अविद्या अनिर्वचनीया अविद्या, सा अविद्या तर्केण न सिद्ध्यति, केवलम् अनुभवेन साक्षिसिद्धा भवति अविद्या। अतः स्वप्रकाशे कुतः अविद्या, ताम् अविद्या विनां कथम् आवृत्तिः इत्यादि स्वानुभूतिः इत्यादि तर्कजालानि असौ स्वानुभूतिः ग्रसति। The opponent, the ajnani, it may raise questions. Kutastha, this Atma Swaprakashaha, it cannot have ignorance. How can ignorance can arise? And tam vina vidya vina katam avritihi iti, such arguments. Tarka jalani. All such arguments are falsified by one's own anubhava, direct experience. So, therefore, Acharya here he says, Anubhuti is powerful than Tarka. Anubhuti Saprakashe Atmani Avidyakatam iti Shanka. The Shanka यदा तार्किकैः या शंका तार्किकैः पृष्टा भवति तत् सर्वम् अहम् अज्ञः इति अपरोक्षानुभवः अस्ति, स्वानुभूतिः अस्ति। स्वानुभूतिः भूत्या पूर्णतया निरस्यति। अविद्या, अतः अविद्या तर्कगोचरा न भवति, अनुभव सिद्धा. So the point is, avidya is possible. How avidya is possible when Atma is Svapakasha? That is the question. And we say avidya is anirvachaniya avidya. It is possible. It cannot establish by tarka. Tarkena tarkanam apekshya swanubhuti eva atra pramanam bhavati. So therefore, by a famous phrase, direct experience is stronger than mere logic. Anubhavaha tarkat baliyan bhavati. Avidya is anubhava siddha. We don't require any pramanam for it. Cannot establish by tarka.
cannot establish tarkajalani ityadi tarkajalani swanubhutihi grasati. Our direct experience swallows. Therefore, avidya is not there. Avidya is not there. Who says? Ajnani says. So, avidya is not there. Therefore, kutastaha nasti. Kutastaha na bhati. Avidyaya atmanaha achadaram bhavati. That he doesn't say. How can all shining, all effulgence atma be obscured by avidya? So, therefore, it is not possible. Iti, when he raises a tarka, a argument, the argument is falsified by swanubhutihi, direct experience, because swanubhutihi anubhavaha tarkat vadiyan. Now, the tika, what he says, tikakara. Nanu bhavanmate atmanah स्वप्रकाशत्वात्. Bhavanmate is siddhantina mate. According to you, atmanah स्वप्रकाशकत्वात्, atma is स्वप्रकाशः के स्वप्रकाशत्वात्, तस्मिन् अविद्या अनुपपद्यते. अविद्यायाः अनुपपत्तिः. कथम अविद्या संभवति? कथम अविद्या न संभवति? Not possible. Therefore, अविद्यायाः अनुपपत्तिः. यथा सूर्ये अंधकारः न संभवति तद्वत्. तेजस्तिमिरयोः इव विरुद्ध स्वभावत्वेन. तेजस्तिमिरवत्, darkness and light, timira. तेजस्तिमिरयोः, both are तेजस्तिमिरवत् तमः प्रकाशवत् विरुद्ध स्वभावत्वेन. लेकिन अध्यास भाष्य तमः प्रकाशवत् आचार्य से विरुद्ध स्वभावत्वेन तयोः संबन्धानुपपत्तेः. They cannot have any संबन्ध. यत्र अंधकारः अस्ति तत्र प्रकाशः न भवति. प्रकाशः नास्ति अतः एव अंधकारः. अतः विरुद्ध स्वभावयोः तमः प्रकाशयोः तेजस्तिमिरयोः तयोः संबन्धानुपपत्तेः. That is हेतु. हेतु for उदाहरणं. The उदाहरण is given. हेतु तमः प्रकाशयोः विरुद्ध स्वभावयोः. विरुद्ध स्वभावः is the कारणं. हेतु विरुद्ध स्वभावत्वेन संबंध अनुपपत्तिः. That is atma and avidya, ajnanam. Anupapattihi, not untenability. Avidya abhave, therefore, avidya abhave cha tatkritam avaranam durnirupyam. Tam vina, avidya vina. When avidya itself is not there, tatkritam avaranam katham sambhavati. There is avaranam. Durnirupyam, difficult to, impossible to establish. Syat. Tad abhave, in the absence of which, when avaranam is not there, when avidya is not there, avaranam is not possible. Avaranam is not there, tad abhave, tan mulakasya, avidya mulakasya, vikshepasyapi asambhavaha, vikshepa also not there. Vikshepa abhave cha, jnana nirvartyasya anartasya, jnana nirvartasya anartasya abhavat. When vikshepa itself is not there, what is that you are going to remove it? By jnanam. That also anartha. It is useless. Therefore, jnana vagyartyam. Therefore, there is no use of knowledge. There is no use of studying Panchadashi. Jnana vagyartyam. No use of studying Shastram. Tataha tat pratipadikam. Shastra. Therefore, tat pratipadikam. Jnana pratipadikam. Brahma pratipadakam. The Shastra pramanam.
tat pratipatakam shastra pramanam api ayyatyameva iti ashankya. If this doubt, iti ashankya, etat sarvam purvokta anubhava bhaditam itihaha. All this purvoktam anubhava bhaditam. These are all dismissed by anubhava. What anubhava? Purvokta anubhava. Purvokta anubhava siddham anubhava bhaditam itiyaha. All these are dismissed by the anubhava, our experience, direct experience. Direct experience, like sushupti avasthayam aham kimapi na janami aham ajnaha maya sukya nidra anubhuyate ajnanamasti anubhutam sushupti avasthayam pratidinam. Therefore, this tarka, this logic, this arguments, these arguments are falsified by our direct experience. Aham na jane, atmanam na jane, atmaswarupam na jane. That is anubhava. Yadipi atma prakasha saprakasha tatapi ajnaha eva aham. That is anubhava siddha. Sushupti avasthayam pratidinam अस्माभिः अनुभूयते न तु केवलं सुषुप्ति अवस्थायां अन्य अवस्थायाम् अपि. Therefore, anubhavaha, by our anubhava, by our experience, it is the tarkikas, the arguments are dismissed. Swanubhutikeva atra pramanam. All cannot be explained by the tarka. So this is anubhava siddha. Avidya, anubhava siddha. We don't require any pramanam, right? Anubhavam is the pramanam. I experience it. Nahi drishte anupapanam nama iti nyayad iti bhavaha. What is seen, that is not there. Drishte anupapanam nama na. What is seen that you cannot dismiss it. Iti nyayad iti bhavaha. Because it is experienced by me. Therefore, how can you say it is not there? So, therefore, it is there. Iti Acharya says. So, therefore, avidya asti. Avidya is there. Sa avidya eva anirvachaniya. Suppose if one dismisses one anubhava, and tarka also has got no end. You cannot establish anything by tarka. Naisha tarkena matirapaneya. Upanishad says, Kathopanishad says, you cannot establish anything just by reasoning. So, you cannot know the truth by reasoning. Therefore, first we have to acknowledge ajnanam, avidya. Then only you will work for jnanam. Ajnanam, this avidya not there, it you cannot say because it is our experience. If you argue atma saprakasha, therefore avidya katam sambhavati. And if avidya is not there, atmanaha avaranam katam sambhavati, ataha avaranam nasti. Iti, that argument will not work. Why? Those arguments are dismissed by our anubhava. Our avidya anubhava. Avidya anubhava is so evident. It is evident avidya anubhava. For something which is directly experienced, for that we don't require any tarka. But that avidya anubhava, that ignorance, further we have to analyze. First we have to accept that avidya, that is, avidya is there. Is it really there? It's another question. That is next step. That is after. First we have to ajnana, that is avidya swikaranam. Only when you accept avidya, then only we will work for removing the avidya. When avidya itself is not accepted and it is
in defending the non-existence of avidya, if you give some false arguments, then you will not take the next step to remove the experienced avidya. So, what is a proof? Samsara is a proof. Avidya is a samsara. So, avidya is not the, how can we say? But Ajnani says. That's why Acharya said, Vidusha Prishtaha Ajnani Vadati Atma Nasti Na Bhati. That is avidya. And avidya is Anubhava Siddha. By Tarkika, he cannot dismiss the Anubhava Siddha. Therefore, Tarka Ityadi Tarka Jalani Asau. That's Swanabhutihi Grasati. It swallows everything. Therefore, avidya is Swanabhutihi Anubhava Siddha Vidya. Cannot falsify it by these arguments. Tarka. Nahi drishte anupampanam nama iti. What is seen, that anupapannam iti na. So what is seen, experienced is, we cannot dismiss it. It is there. Therefore, kutaste saprakashe kutaha vidya. The prashtaha is false. Anubhava siddhatvat. This tarka will not work. Therefore, this avidya has to be accepted and we have to explore the avidya. Then we will come to the conclusion later. This avidya is anirvachaniya avidya. Tasya vastavika astitvam nasti. At the same time, nasti iti api na vaktum shakyate. Asti ched, if it is asti na prasajyeta, nasti ched na vaseta. If it is not there, then it cannot shine. That avidya cannot be. If it is not there, avidya is not there, samsara not possible. If it is there, then you cannot remove it. So therefore, in between, anirvachaniyam. Like the serpent, sarpa on the rope. It is there for the person who sees. That is why there is Brahma, there is fear for the person. Not there, we cannot say it is there. Is it really there? Not there. Therefore, kinchit bhavarupam. Therefore, jnana virodhi ajnanam. In the rays of the rope knowledge, the serpent knowledge goes away. Therefore, ajnana virodhi. For that, we have to accept avidya. So that's what Acharya establishes here. You cannot establish it by tarka. It is anubhava siddha iti. The next shloka, you'll see in the next class. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadhaya Purnameva Vashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Dhanyavadah. ಧನ್ಯವಾದः ಜಿ. ಧನ್ಯವಾದ ಗುರುಜಿ. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ ಧನ್ಯವಾದ ಶರಣಜಿ. Dhanyavadah.